प्रातः स्मरामि हृदि संस्फुरतात्मतत्त्वं सच्चित्सुखं परमहंसगतिं तुरीयं यत्स्वप्नजागरसुषुप्तिम् अवैति नित्यं तद्ब्रह्म निष्कलमहं न च भूतसङ्गः। प्रातर्भजामि मनसा वचसामगम्यं वाचो विभान्ति निखिला यदनुग्रहेण यन्नेति नेति वचनेर्निगमा अवोचुः तं देवदेवम् अजम् अच्युतम् आहुरग्रयम्। प्रातर्नमामि तमसः परमर्कवर्णं पूर्णं सनातनपदं पुरुषोत्तमाख्यं यस्मिन् इदं जगदशेषमशेषमूर्तौ रज्ज्वां भुजङ्गम इव प्रतिभासितं वै। श्लोकत्रयम् इदं पुण्यं लोकत्रयं विभूषणं प्रातःकाले पठेद्यस्तु सा गच्छेत् परमं पदं, सा गच्छेत् परमं पदम्।